वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकारेषु सर्वदा सर्वमङ्गलमङ्गले शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते मोरया मोरया मे बाळताने सेवा करुकाय दाने अन्याय माझे कोट्यानुकोटि मोरेश्वरा पोटी। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तु ते सदा सर्वदा योग तुझा घडावा। तुझे कारणी देह माझा उपेक्षो न गुणवन्ता अनन्ता रघुनायकामागनेः चियाता जा यास्थलिहे मनजाय माझे त्या त्यास्थळि ते तुझे मीठे वितो मस्तकजाठिकानि ते ते तुझे सद्गुरुपायतोहि वसुदेवसुतं देवं कंसचानूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् गुरुर्ब्रह्मा गुरुर्विष्णु, गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः सन्ध्याकळा दिवा लक्ष्मीचा एव आमचा नमस्कार सदाशिवा दिव्या दिव्या, दिव्या दिपोत्कार कानी दिव्याला दिव्यालबाहुन् नमस्कार रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः मुखं करोति वाचालं पङ्गुं लङ्घयति गिरिं यत्कृपात्तमहं वन्दे परमानन्दमाधवं दोळ्यान्नि भगतो ध्वनिपरिसतो कानिपदी चालतो जिह्वे नेरसाखितो मधुरहि वाचे मुखी बोलतो हा घ्यावया बहुसाल कामकरतो विश्रान्ति हि ध्यावया उटतो ईश्वराची दया कैलास राणा शिवचन्द्रमौळी अनिन्द्रमाता भ्रुकुटिझालि कारुण्यसिन्धो भवदुःखहारी तुजवीन शम्भो मजको न तारी मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वा नरयूथमुख्यं श्रीरामदूतं शरणं प्रबधे हरि चाहति एकरङ्गीतकाठी हरि उभाराहिलाभीवरे वाळ वंटी तुरा खो विला मस्तती मंजरीसा आशा विठो बा दे खिलाफ पंढरीसा हरीचा घरी सेवया तूप पोळा हरी वाडी तो ब्राह्मणा वेळ असे ब्राह्मण जे उणी तृप्त झाले विडा दक्षिणा देऊनी गोळ विले या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः